శ్రీమాత్రే నమః. శ్రీ గురుభ్యో నమః. భక్త జనావళికి వందనం. శ్రీకృష్ణ భగవానుడి ప్రేరణతో పరాశర మహర్షి విరచితమైన శ్రీకృష్ణ సహస్రనామం బ్రహ్మశ్రీ కుప్ప వెంకటకృష్ణమూర్తి గారి పర్యవేక్షణలో వారి ఆశీస్సులతో బ్రహ్మశ్రీ సామవేదం షణ్ముఖ శర్మ గారి ఆశీస్సులతో ప్రోత్సాహంతో నిత్యపారాయణ యుక్తమైన శ్రీకృష్ణ సహస్రనామాన్ని శ్రీమతి వేమూరి సరోజిని గారు జతగా శ్రీమతి మొక్కరాల కామేశ్వరి గారు భక్తియుక్తంగా సమర్పిస్తున్న ఈ సహస్రనామావళిని భక్తకోటి విని ఆనందిస్తారని మమ్మల్ని ఆశీర్వదిస్తారని కోరుకుంటూ వినమ్రంగా భవదీయుడు సుబ్రహ్మణ్య దీక్షితులు, కొండపల్లి. శ్రీకృష్ణ శరణం మమ. హంసాయ దశరంగ్లయాయ నిరీక్షకాయ కృష్ణాయ మృష్టయతతే నిరుపక్రమాయ సత్సంగ్రహాయ భవపాంథ నిజాశ్రమాప్తౌ అంతే పరిష్టగతయే హరయే నమస్తే. కలవు కేశవ కీర్తన. యజ్ఞాల వల్ల, ధ్యానాల వల్ల, యోగాల వల్ల ఎంతో కష్టసాధ్యమైనటువంటి కైవల్యాన్ని కేవలం కేశవ సంకీర్తన వల్లనే సంపాదించుకోగలం అని భాగవత ధర్మం పలుకుతున్నటువంటి మహావాక్కు. శ్రీకృష్ణుని యొక్క ప్రతి నామం కూడా మంత్రమే. నారాయణుడు వేదవేద్యమైన పరతత్వం. ఆ పరతత్వం సచ్చిదానంద ఘనం. ఆ సచ్చిదానందమైనటువంటి ఈశ్వర చైతన్యం యథాతథంగా భూమిపై దిగి నడయాలనేటువంటి దివ్యావతారం కృష్ణావతారం. వేదవేద్యమైన తత్వం తన లీలల్లో ప్రకటిస్తే వేదమంత్రాలన్నింటినీ తన నామాలుగా అందించాడు శ్రీకృష్ణ పరమాత్మ. అందుకే వేదాల్లో పేర్కొన్న ప్రతి నామానికి కృష్ణావతారంలో మరి ఒక దివ్యార్థాన్ని కల్పన చేస్తూ తన నామాలను సంకీర్తన రత్నాలుగా అందించాడు ఆ అవతారమూర్తి. ప్రతి ఒక్క నామము కూడా ఒక అవతారమే. నామం అనేది కేవలం అక్షరం మాత్రమే కాదు, అది భగవాను యొక్క శబ్దావతారం. అందుకే మనకి నామస్మరణాదన్యోపాయం నహి పశ్యామో భవతరణి అని మహర్షులు పేర్కొన్నారు. మనం తరించడానికి నామస్మరణీయ మార్గమని తెలియజేశారు. ఒక్కొక్క నామం మంత్రం మాత్రమే కాకుండా ఆ నామం ద్వారా భగవాను యొక్క ఒక లీల, ఒక మహిమ, ఒక దివ్య గుణం కూడా ప్రస్ఫుటంగా మనకి ద్యోతకమవుతాయి. ఆ కారణం చేతనే నామ విద్య అనేది భారతీయ స్తోత్ర సంప్రదాయంలో ప్రముఖ స్థానాన్ని ఆక్రమించింది. సహస్రనామ విద్య అంటే పరమాత్మ యొక్క తత్వాన్ని, మహిమని వివిధ విధాలుగా మనకి తెలియజేసేటువంటి సూత్రము. ఒక్కొక్క నామం ద్వారా ఆ దేవతా విద్య మనకి అందుతూ ఉంటుంది. అందుకే నామములు దేవతా విద్యగా మనం పేర్కొంటున్నాం. శబ్ద అవతారములైన కృష్ణుని యొక్క ప్రతి నామము కూడా కోట్లాది మంత్రాలతో సమానము అని గర్గాది మహర్షులు చెప్పారు. అసలు శ్రీకృష్ణ నామమే కోటి విష్ణునామాలతో సమానము అని గర్గమహాముని యొక్క వాక్కు. కృష్ణ అనే నామానికి సచ్చిదానంద ఘనుడు, పాప సంహారకుడు, జగదాకర్షణశీలుడు అనే మూడు రకాల అర్థాలున్నాయి. ఇలా ప్రతి అర్థానికి పరమార్థాలు చాలా కనిపిస్తూ ఉంటాయి. గోవింద, ముకుంద, గోపాల ఇలాంటి వేదవేద్యమైన నామాలన్నిటికీ లీలాపరమైన మధురార్థాలను అందించిన వాడు శ్రీకృష్ణ పరమాత్మ. గోవింద అని కీర్తించినప్పుడు వేదవేద్యమైన పరతత్వంతో పాటు గోవుల్ని కాచుకునేటువంటి దొర శ్రీకృష్ణ పరమాత్మ మనకు స్ఫురిస్తాడు. అలాగా ఒక్కొక్క నామంలో వేదపరమైన అర్థం, లీలాపరమైన పరమార్థం రెండూ కనిపిస్తున్నాయి. అన్ని అర్థాలను కలబోసుకుని పరమార్థాన్ని పరమసులభంగా అందించే కృష్ణనామాలని వేల సంఖ్యలో సమకూర్చినటువంటి దివ్య గ్రంథం శ్రీకృష్ణ సహస్రనామ స్తోత్రం. అలాంటి కృష్ణనామాలని పారాయణ చేసి జన్మని చరితార్థం చేసుకునేటువంటి యోగాన్ని శ్రీ పరాశర మహర్షి అనుగ్రహించారు. పారాయణ యోగ్యమైన ఈ నామాలను శ్రవణం చేసి, పఠనం చేసి, పారాయణ చేసి తరించుదా. సర్వం శ్రీకృష్ణార్పణమస్తు. హరి ఓం. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్। सर्वविघ्नोपशान्तये। श्रीमद्रुक्मिमहीपाल वंशरक्षामणिस्थिरः राजा हरिहरः क्षोणीं रक्षत्यम्बुधिमेखलाम्। स राजा सर्वतन्त्रज्ञः समभ्यर्च्य वरप्रदम् देवं श्रियपतिं स्तुत्या समस्तौद्वेदवेदितम्। तस्य हृष्टाशयस्तुत्या विष्णुर्गोपाङ्गनावृतः। स पिञ्चश्यामलं रूपं पिञ्चोत्थं समदर्शयत्। स पुनः स्वात्मविन्यस्तचित्तं हरिहरं नृपम् अभिषिच्य कृपावर्षैरभाषत कृताञ्जलिम्। श्रीभगवानुवाच मामवेहि महाभाग कृष्णं कृत्यविदां वर। पुरस्थितोऽस्मि त्वद्भक्त्या पूर्णाः सन्तु मनोरथाः। संरक्षणाय शिष्टानां दुष्टानां शिक्षणाय च समृद्ध्यैवेद धर्माणां ममांशस्त्वमिहोदितः। राजन्नाम सहस्रेण रामो नाम्नां स्तुतस्त्वया। सोऽहं सर्वविदा तस्मात् प्रसन्नोऽस्मि विशेषतः। मामपि त्वं महाभाग मदीयचरितात्मना सम्प्रीणय सहस्रेण नाम्नां सर्वार्थदायिनाम्। पराशरेण मुनिना व्यासेनाम्नायदर्शिना स्वात्मभाजा सुखेनापि सूक्तेऽप्येतद्विभावितम्। तं हि त्वमनुसन्धेहि सहस्रशिरसं प्रभुं दत्तान्येषु मयान्यस्तं सहस्रं रक्षयिष्यति। इदं विश्वहितार्थाय रसनारङ्गगोचरम् प्रकाशयत्वं मेदिन्यां परमागमसम्मतम्। इदं शठाय मूर्खाय नास्तिकाय विकीर्णिने असूयने हितायापि न प्रकाश्यं कदाचन। विवेकिने विशुद्धाय वेदमार्गानुसारिणे आस्तिकायात्मनिष्ठाय स्वात्मन्यनुसृतोदयम्। कृष्णनाम सहस्रं वै कृतधीरे तदीरयेत्। ॐ अस्य श्रीकृष्णसहस्रनामस्तोत्रमन्त्रस्य पराशर ऋषिः अनुष्टुप् छन्दः श्रीकृष्णः परमात्मा देवता श्रीकृष्णेति बीजं श्रीवल्लभेति शक्तिः साङ्गीति कीलकं श्रीकृष्णप्रीत्यर्थे जपे विनियोगः। ध्यानम् केषाञ्चित् प्रेम पुंसां विगलितमनसां बाललीलाविलासं केषां गोपाललीलाङ्कित रसिकतनुर्वेणुवाद्येन देवं केषां वामा समाजे जनितमनसिजो दैत्यदर्पापहैवं ज्ञात्वा भिन्नाभिलाषं सजयति जगतामीश्वरस्तादृशोऽभूत्। क्षीराब्धौ कृतसंस्तरसुरगणैर्ब्रह्मादिभिः पण्डितैः प्रोद्भूतो वसुदेव सद्मनि मुदा चिक्रीडयो गोकुले। कंसध्वंसकृते जगाम मधुरां सारामसद्वारकाम् गोपालोऽखिल गोपिका जनसखः पायादपायात्सनः। पुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावदं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरम्। गोपीनां नयनोत्पलार्चिततनुं भोगोपसङ्घावृतं गोविन्दं कलवेणुवादनरतं दिव्याङ्गभूषं भजे। ॐ कृष्ण श्रीवल्लभसाङ्गी विश्वक्सेनस्वसिद्धिदः क्षीरोदधामाव्यूहेशः शेषसायी जगन्मयः भक्तिगम्यस्त्रयी मूर्तिः भारार्तवसुधास्तुतः देवदेवो दया सिन्धुः देवदेव शिखामणिः सुखभावः सुखाधारो मुकुन्दो मुदिताशयः अविक्रियः क्रियामूर्तिः अध्यात्मस्वस्वरूपवान् शिष्टाभिलक्ष्यो भूतात्मा धर्मत्राणार्धचेष्टितः अन्तर्यामी कलारूपः कालावयवसाक्षिकः। वसुधायासहरणो नारद प्रेरणोन्मुखः प्रभूष्णुर्नारदोद्गीतो लोकरक्षापरायणः। रौहिणेयकृतानन्दो योगज्ञाननियोजकः महागुहान्तर्निक्षिप्तः पुराणवपुरात्मवान्। सूरवंशैकधीशौरिः कंसशङ्काविषादकृत् वसुदेवोल्लसच्छक्तिः देवक्यष्टमगर्भगः। वसुदेवसुतः श्रीमान् देवकीनन्दनो हरिः आश्चर्यबाल श्रीवत्स लक्ष्मवक्षाश्चतुर्भुजः। स्वभावोत्कृष्ट सद्भावः कृष्णाष्टम्यन्त सम्भवः प्राजापत्यर्ष सम्भूतो निशीथ समयोदितः। शङ्खचक्रगदा पद्मपाणिः पद्मनिभेक्षणः किरीटी कौस्तुभोरस्कः स्फुरन्मकरकुण्डलः। पीतवासा घनश्यामः कुञ्चिताञ्चितकुन्तलः सुव्यक्तव्यक्ताभरणः सूतिकागृहभूषणः। कारागारान्धकारघ्नः पितृप्राग्जन्मसूचकः वसुदेवस्तुतिप्रीतः तापत्रयनिवारणः। निरवध्यः क्रियामूर्तिः न्यायवाक्यनियोजकः अदृष्टचेष्टः कूटस्थो धृतलौकिकविग्रहः। महर्षिमानसोल्लासो महामङ्गलदायकः सन्तोषितसुरव्रातः साधुचित्तप्रसादकः। जनकोपायनिर्देष्टा देवकीनयनोत्सवः पितृपाणिपरिष्कारो मोहितागाररक्षकः। स्वशक्त्युद्घाटिताशेषकवाटः पितृवाहकः शेषोरगफणाच्छत्रः शेषोक्ताख्यासहस्रकः। यमुनापूरविध्वंसी स्वभासोद्भासितव्रजः कृतात्मविद्याविन्यासो योगमायाग्रसम्भवः। दुर्गानिवेदितोद्भावो यशोदातल्पसायकः नन्दगोपोत्सवस्फूर्तिः व्रजानन्दकरोदयः। सुजातजातकर्मश्रीः गोपी भद्रोक्तिनिर्वृतः अलीकनिद्रोपगमः पूतनास्तनपीडनः। स्तन्यात्तपूतना प्राणः पूतनाक्रोशकारकः विन्यस्तरक्षा गोधूलिः यशोदाकरलालितः। नन्दाघ्रातशिरो मध्यः पूतना सुगतिप्रदः बालः पर्यङ्कनिद्राळुः मुखार्पितपदाङ्गुलिः। अञ्जनस्निग्धनयनः पर्यायाङ्कुरितस्मितः लीलाक्षस्तरळालोकः सकटासुरभञ्जनः। द्विजोदितस्वस्त्ययनो मन्त्रभूतजलाप्लुतः यशोदोत्सङ्गपर्यङ्को यशोदामुखवीक्षकः। यशोदास्तन्यमुदितः तृणावर्तादिदुःसहः तृणावर्तासुरध्वंसी मातृविस्मयकारकः। प्रशस्तनामकरणो जानुचङ्क्रमणोत्सुकः व्यालम्बिचूलिकारत्नो घोषगोपप्रहर्षणः। स्वमुखप्रतिबिम्बार्धी ग्रीवाव्याघ्रनखोज्ज्वलः पङ्कानुलेपरुचिरो मांसलोरुकटीतटः। दृष्टजानुकरद्वन्द्वः प्रतिबिम्बानुकारकृत् अव्यक्तवर्णवाग्वृत्ति स्मितलक्ष्यरदोद्गमः। धात्रीकरसमालम्बी प्रस्खलच्चित्रचङ्क्रमः अनुरूपवयस्याढ्यः चारुकौमारचापलः। वत्सपुच्छ समाकृष्टो वत्सपुच्छविकर्षणः विस्मारितान्यव्यापारो गोपगोपीमुदावहः। अकालवत्स निर्मोक्ता व्रजव्याक्रोशसुस्मितः नवनीतमहाचोरो दारकाहारदायकः। पीठोलूखलसोपानः क्षीरभाण्डविभेदनः सिक्यभाण्डसमाकर्षी ध्वान्तागारप्रवेशकृत्। भूषारत्नप्रकाशाढ्यो गोप्युपालम्भभर्त्सितः परागधूसराकारो मृद्भक्षणकृते क्षणः। बालोक्तमृत्कधारम्भो मित्रान्तर्गूढविग्रहः कृतसन्त्रासलोलाक्षो जननी प्रत्ययावहः। मातृदृश्यात्तवदनो वक्त्रलक्ष्यचराचरः यशोदालालितस्वात्मा स्वयं स्वाच्छन्द्यमोहनः सवित्री स्नेह संसृष्टः सवित्रीस्तनलोलुपः नवनीतार्थना ब्रह्मो नवनीतमहाशनः वृषाकोपप्रकम्पोष्ठो गोष्ठाङ्गणविलोकनः दधिमन्दघटीभेत्ता किङ्किणीक्वाणसूचितः हय्यङ्गवीनरसिको मृषाश्रुश्चौर्यशङ्कितः जननी श्रमविज्ञाता दामबन्धनियन्त्रितः दामाकल्पश्चलापाङ्गो गाढोलूखलबन्धनः आकृष्टोलूखलोऽनन्तः कुबेरसुतशापवित् नारदोक्तिपरामर्शी यमलार्जुनभञ्जनः धनदात्मजसङ्घुष्टो नन्दमोचितबन्धनः बालकोद्गीतनिरतो बाहुक्षेपोदितप्रियः आत्मज्ञो मित्रवशगो गोपीगीतगुणोदयः प्रस्थानशकटारूढो वृन्दावनकृतालयः गोवत्सपालनैकाग्रो नानाक्रीडापरिच्छदः क्षेपणीक्षेपणप्रीतो वेणुवाद्यविशारदः वृषवत्सानुकरणो वृषध्वानविडम्बनः नियुद्धलीला संहृष्टः पूजानुकृतकोकिलः उपात्तहंसगमनः सर्वजन्तुरुतानुकृत् भृङ्गानकारी दध्यन्न चोरो वत्सपुरःसरः बलीबकासुरग्राही बकतालुप्रदाहकः भीतगोपार्भकाहूतो बकचञ्चुविदारणः बकासुरारिर्गोपालो बालो बालाद्भुतावहः बलभद्रसमाश्लिष्टः कृतक्रीडानिलायनः क्रीडासेतुविधानज्ञः प्लवङ्गोत्प्लवनोद्भुतः कन्दुकक्रीडनो लुप्त नन्दादिभववेदनः सुमनोऽलङ्कृतशिराः स्वादुस्निग्धान्नसिक्यभृत् गुञ्जाप्रालम्बनच्छन्नः पिञ्चैरलकवेषकृत् वन्यासनप्रियशृङ्गः अवाकारितवत्सकः मनोज्ञपल्लवोत्तंस पुष्पस्वेच्छात्तषट्पदः मञ्जुसिञ्जितमञ्जीरचरणः करकङ्कणः अन्योन्यशासनक्रीडापटुः परमकैतवः प्रतिध्वानप्रमुदितः शाखाचतुरचङ्क्रमः अघदानवसंहर्ता व्रजविघ्नविनाशनः व्रजसञ्जीवनश्रेयो निधिर्दानवमुक्तिदः कालिन्दीपुलिनासीनः सह भुक्तव्रजार्भकः कक्षाजठरविन्यस्तवेणुर्वल्लवचेष्टितः भुजसन्ध्यन्तरन्यस्त शृङ्गवेत्रशुचिस्मितः वामपाणिस्थदध्यन्न कबलः कलभाषणः अङ्गुल्यन्तरविन्यस्तफलः परमपावनः अदृश्यतन्नखान्वेषी वल्लवार्भकभीतिः अदृष्टवत्सभव्रातो ब्रह्मविज्ञातवैभवः गोवत्सवत्सभान्वेषी विराट्पुरुषविग्रहः स्वसङ्कल्पानुरूपार्धो वत्सवत्सपरूपधृक् यथा वत्सक्रियारूपो यथा स्थाननिवेशनः यथा व्रजार्भकाकारो गोगोपीस्तन्यपःसुखी चिराद्विलोकितो दान्तो ब्रह्मा विज्ञातवैभवः विचित्रशक्तिर्व्यालीन सृष्टगोवत्सवत्सपः ब्रह्मत्रपाकरो धातृस्तुत सर्वार्थसाधकः ब्रह्मा ब्रह्ममयो व्यक्तः तेजोरूपः सुखात्मकः निरुक्तं व्याकृतिर्व्यक्तो निरालम्बनभावनः प्रभविष्णुरदन्द्रीको देवपक्षार्धरूपधृक् अकामः सर्ववेदादिरणीयस्थूलरूपवान् व्यापी व्याप्यः कृपाकर्ता विचित्राचारसम्मतः छन्दोमयः प्रधानात्मा मूर्ता मूर्तद्वयाकृतिः अनेकमूर्तिरक्रोधः परः प्रकृतिरक्रमः सकलावरणोपेतः सर्वदेवो महेश्वरः महाप्रभावनः पूर्ववत्सवत्सपदर्शकः। कृष्टयादव गोपालो गोपालोकनहर्षितः स्मितेक्षा हर्षित ब्रह्मा भक्तवत्सलवाक्प्रियः ब्रह्मानन्दाश्रुधौताङ्घ्रिः लीला वैचित्र्यकोविदः बलभद्रैकहृदयो नामाकारितगोकुलः गोपालबालको भव्यो रज्जुयज्ञोपवीतवान् वृक्षच्छाया हता शान्तिः गोपोत्सङ्गोपबर्हणः गोपसंवाहितपदो गोपव्यजनवीजितः गोपगानसुखो निद्रः श्रीरामार्जितसौहृदः सुनन्दसुहृदेकात्मा सुबलप्राणरञ्जनः तालीवनकृतक्रीडो बलपातितधेनुकः गोपी सौभाग्यसम्भाव्यो गोधूलिच्छुरितालकः गोपी विरह सन्तप्तो गोपिकाकृतमज्जनः प्रलम्बबाहुरुत्फुल्ल पुण्डरीकावतंसकः विलासललितस्मेर गर्भलीलावलोकनः सद्भूषणानुलेपाढ्यो जनन्युपहृतान्नभुक् वरशय्याशयो राधा प्रेमसल्लापनिर्वृतः यमुनातटसञ्चारी विषात्तव्रजहर्षदः काळीयक्रोधजनकः वृद्धा हि कुलवेष्टितः काळीया हि फणारङ्गनटः काळीयमर्दनः नागपत्नी स्तुतिप्रीतो नानावेषसमृद्धिकृत् अविषक्तदृगात्मेशः स्वदृगात्मस्तुतिप्रियः सर्वेश्वरः सर्वगुणः प्रसिद्धः सर्वसात्वतः अकुण्ठधामा चन्द्रार्क दृष्टिराकार निर्मलः अनिर्देशगतिर्नागवनितापतिभैक्षदः स्वाङ्घ्रिमुद्राङ्क नागेन्द्रमूर्धा काळीय संस्तुतः अभयो विश्वतश्चक्षुः सुतोत्तमगुणप्रभुः अहमात्मा मरुत्प्राणः परमात्माद्युशीर्षवान् नागोपायन हृष्टात्मा हृदोत्सारितकाळियः बलभद्रसुखालापो गोपालिङ्गन निर्वृतः दावाग्निभीत गोपाल गोप्ता दावाग्निनाशनः नयनाच्छादन क्रीडा लम्पटो नृपवेष्टितः काकपक्षधरः सौम्यो बलवाहक केळिमान् बलपातित दुर्धर्ष प्रलम्बो बलवत्सलः मुञ्जाटव्यग्निशमनः प्रावृट्कालविनोदवान् शिलान्यस्तान्न भृद्यैत्य संहर्ता शाद्वलासनः सदाप्तगोपिकोद्गीतः कर्णिकारावतंसकः नटवेषधरः पद्ममालाङ्को गोपिकावृतः गोपी मनोहरापाङ्गो वेणुवादन तत्परः विन्यस्तवदनाम्भोजः चारुशब्दकृताननः बिम्बाधरार्पितोदार वेणुर्विश्वविमोहनः व्रजसंवर्णितश्राव्य वेणुनादश्रुतिप्रियः गोगोपगोपी जन्मेप्सु ब्रह्मेन्द्राद्यभिवन्दितः गीतश्रुतिसरित्पूरो नादनर्पितबर्हिणः रागपल्लविधस्थाणुः गीतानमितपादपः विस्मारिततृणग्रास मृगो मृगविलोभितः व्याघ्रादिहिंस्रसहजवैरहर्ता सुगायनः गाढोदीरितगोवृन्द प्रेमोत्कर्णिततर्नकः निष्पन्दयान ब्रह्मादिवीक्षितो विश्ववन्दितः शाखोत्तीर्णशकुन्तौघः छत्रायितवलाहकः प्रसन्नः परमानन्दश्चत्रायितचराचरः गोपिकामदनो गोपी कुचकुङ्कुममुद्रितः गोपकन्या जलक्रीडा हृष्टो गोप्यां सुखापहृत् स्कन्धारोपित गोपस्त्री वासा कुन्दनिभस्मितः गोपी नेत्रोत्पलशशि गोपिकायाचितांशुकः गोपी नमस्क्रियादेष्टा गोप्येककरवन्दितः गोप्यञ्जलिविशेषार्धी गोपक्रीडा विलोभितः शान्तवासस्फुरद्गोपी कृताञ्जलिरघापहः गोपी केळिविलासार्धी गोपी सम्पूर्णकामदः गोपस्त्रीवस्त्रदो गोपी चित्तचोरः कुतूहली वृन्दावनप्रियो गोपबन्धुर्यज्वानयाचिता। यज्ञेशो यज्ञभावज्ञो यज्ञपत्न्यभिवाञ्छितः। मुनिपत्नी वितीर्णान्न तृप्तो मुनिवधूप्रियः। द्विजपत्न्यभिभावज्ञो द्विजपत्नी वरप्रदः। पतिरुद्ध सती मोक्षप्रदो द्विजविमोहिता। मुनिज्ञानप्रदो यज्वस्तुतो वासवयागवित्। पितृप्रोक्तक्रियारूप शक्रयागनिवारणः। शक्रामर्षकरः शक्रवृष्टिप्रशमनोन्मुखः। गोवर्धनधरो गोप गोवृन्दत्राणतत्परः। गोवर्धनगिरिच्छत्र चण्डदण्डभुजार्गणः। सप्ताहविधृताद्रीन्द्रो मेघवाहनगर्वः। भुजाग्रोपरि विन्यस्त क्ष्माधरक्ष्माभृदच्युतः। स्वस्थानस्थापितगिरिः गोपीदध्यक्षतार्चितः। सुमनः सुमनो वृष्टिहृष्टो वासववन्दितः। कामधेनुपयपूराभिषिक्तः सुरभिस्तुतः। धराङ्गिरोषधीरोमा धर्मगोप्ता मनोमयः। ज्ञानयज्ञप्रियः शास्त्र नेत्र सर्वार्धसारथिः। ऐरावतकरानीतवियद्गङ्गाप्लुतो विभुः। ब्रह्माभिषिक्तो गोगोप्ता सर्वलोकशुभङ्करः। सर्ववेदमयो मग्ननन्दान्वेषी पितृप्रियः। वरुणो दीनिदात्मेक्षा कौतुको वरुणार्चितः। वरुणानीतजनको गोपज्ञातात्मवैभवः। स्वर्लोकालोकसंहृष्ट गोपवर्गत्रिवर्गदः। ब्रह्महृद्गोपितो गोपद्रष्टा ब्रह्मपदप्रदः। शरच्चन्द्रविहारोत्कः श्रीपतिर्वशकोक्षमः। भयापहो भर्तृरुद्ध गोपिकाध्यानगोचरः। गोपिकानयनास्वाद्यो गोपीनर्मोक्तिनिर्वृतः। गोपिकामानहरणो गोपिकाशतयूधपः। वैजयन्ती स्रगाकल्पो गोपिकामानवर्धनः। गोपकान्ता सुनिर्देष्टा कान्तो मन्मथमन्मदः। स्वात्मास्य दत्तताम्बूलः फलितोत्कृष्टयौवनः। वल्लवीस्तनसक्ताक्षो वल्लवी प्रेमचालितः। गोपी चेलाञ्चलासीनो गोपी नेत्राब्जषट्पदः। रासक्रीडा समासक्तो गोपी मण्डलमण्डनः। गोपी हेममणिश्रेणि मध्येन्द्रमणिरुज्ज्वलः। विद्याधरेन्दुशापघ्नः शङ्खचूडशिरोहरः। शङ्खचूडशिरोरत्न सम्प्रीणितबलो नखः। अरिष्टारिष्टकृद्दुष्ट केशिदैत्यनिषूदनः। सरसस्मितमुखः सुस्थिरो विरहाकुलः। सङ्कर्षणार्चितप्रीतिः अक्रूरध्यानगोचरः। अक्रूरसंस्तुतो गूढो गुणवृत्त्युपलक्षितः। प्रमाणगम्यस्तन्मात्रा वयवी बुद्धितत्परः। सर्वप्रमाणभ्रमधीः सर्वप्रत्ययसाधकः। पुरुषश्च प्रधानात्मा विपर्यासविलोचनः। मधुराजनसंवीक्ष्यो रजकप्रतिघातकः। विचित्राम्बरसंवीतो मालाकारवरप्रदः। कुब्जावक्रत्वनिर्मोक्ता कुब्जा यौवनदायकः। कुब्जाङ्गरागसुरभिः कंसकोदण्डखण्डनः। धीरकुवलयापीडमर्दनः कंसभीतिकृत्। दन्तिदन्तायुधो रङ्गत्रासको मल्लयुद्धवित्। चाणूरहन्ता कंसारिः देवकी हर्षदायकः। वसुदेवपदानम्रः पितृबन्धविमोचनः। उर्वी भयापहो भूप उग्रसेनाधिपत्यदः। आज्ञास्थितशचीनादः सुधर्मानयनक्षमः। आद्यो द्विजातिसत्कर्ता शिष्टाचारप्रदर्शकः। सान्दीपनिकृताभ्यस्त विद्याभ्यासैकधीः गुर्वभीष्टक्रियादक्षः पश्चिमोदधिपूजितः। हतपञ्चजनप्राप्त पाञ्चजन्योऽयमार्चितः। धर्मराजजयानीत गुरुपुत्र उरुक्रमः। गुरुपुत्रप्रदशास्ता मधुराजनमानदः। जामदग्न्यसमभ्यर्च्यो गोमन्तगिरिसञ्चरः। गोमन्तदावशमनो गरुडानीतभूषणः चक्राद्यायुधसंशोभी जरासन्धमदापहः शृगालावनिपालघ्नः शृगालात्मजराज्यदः विध्वस्तकालयवनो मुचुकुन्दवरप्रदः आज्ञापितमहाम्बोधिः द्वारकापुरकल्पनः द्वारकानिलयो रुक्मिमानहन्ताय दूद्वहः रुचिरो रुक्मिणीजानिः प्रद्युम्नजनकप्रभुः अपाकृतत्रिलोकार्तिः अनिरुद्धपितामहः अनिरुद्धपदान्वेषी चक्री गरुडवाहनः बाणासुरपुरीरोद्धा रक्षाज्वलनयन्त्रजित् धूतप्रमदसंरम्भो जितमाहेश्वरज्वरः षट्चक्रशक्तिनिर्जेता भूतभेताळमोहकृत् शम्भुत्रिशूलनिच्छम्भुजृम्भणः शम्भुसंस्तुतः इन्द्रियात्मेन्दुहृदयः सर्वयोगेश्वरेश्वरः हिरण्यगर्भहृदयो मोहावर्तनिवर्तनः आत्मज्ञाननिधिर्मेधा कोशस्तन्मात्ररूपवान् इन्द्रोऽग्निवदनः कालनाभः सर्वागमाध्वगः तुरीयः सर्वधीसाक्षी द्वन्द्वारामात्मदूरगः अज्ञातपारो वश्य श्रीरव्याकृतविहारवान् आत्मप्रदीपो विज्ञानमात्रात्मा श्रीनिकेतनः बाणबाहुवनच्छेत्ता महेन्द्रप्रीतिवर्धनः अनिरुद्धनिरोधज्ञो जलेशाहृतगोकुलः जलेशविजयी वीरः सत्राजिद्रत्नयाचकः प्रसेनान्वेषणोद्युक्तो जाम्बवद्धृतरत्नदः जिदर्क्षराजतनया हर्ता जाम्बवती प्रियः सत्यभामा प्रियः कामश्च तधन्वशिरोहरः काळिन्दीपतिरक्रूरबन्धुरक्रूररत्नदः कैकेयी रमणो भद्रा भर्ता नाग्नजितीधवः माद्री मनोहरस्यैभ्या प्राणबन्धुरुक्रमः सुशीलादयितो मित्रविन्दा नेत्रमहोत्सवः लक्ष्मणावल्लभो रुद्ध प्राग्ज्योतिषमहापुरः सुरपाशावृगिच्छेदी मुरारिः क्रूरयुद्धवित् हयग्रीवशिरोहर्ता सर्वात्मा सर्वदर्शनः नरकासुरविच्छेत्ता नरकात्मजराज्यदः पृथ्वीस्तुतप्रकाशात्मा हृद्यो यज्ञफलप्रदः गुणग्राही गुणद्रष्टा गूढस्वात्मा विभूतिमान् कविर्जगदुपद्रष्टा परमाक्षरविग्रहः प्रपन्नपालनो माली महद्ब्रह्मविवर्धनः वाच्यवाचकशक्त्यर्थः सर्वव्याकृतसिद्धिदः स्वयं प्रभुरनिर्वेद्यः स्वप्रकाशश्चिरन्तनः नादात्मा मन्त्रकोटीशो नानावादनिरोधकः कन्दर्पकोटिलावण्यः परार्धैकप्रयोजकः अमरीकृतदेवौघः कन्यकाबन्धमोचनः षोडशस्त्रीसहस्रेशः कान्तः कान्तामनोभवः क्रीडारत्नाचलाहर्ता वरुणच्छत्रशोभितः शक्राभिवन्दितः शक्रजननी कुण्डलप्रदः अदितिप्रस्तुतस्तोत्रो ब्राह्मणोद्घुष्टचेष्टनः पुराणः संयमी जन्मा लिप्तः षड्विंशकोर्धदः यशस्य नीतिराद्यन्तरहितः सत्कथा प्रियः ब्रह्मबोधः परानन्दः पारिजातापहारकः पौण्ड्रकप्राणहरणः काशीराजनिषूदनः कृत्यागर्वप्रशमनो विचक्रवधदीक्षितः कंसविध्वंसनः साम्बजनकोडिम्बकार्दनः मुनिर्गोप्ता पितृवरप्रदः सवनदीक्षितः रधिसारथ्यनिर्देष्टा फाल्गुनः फाल्गुनिप्रियः सप्ताधिस्तम्भनोद्भातो हरिः सप्ताब्धिभेदनः आत्मप्रकाशः पूर्णश्रीरादिनारायणेक्षितः विप्रपुत्रप्रदश्चैव सर्वमातृसुतप्रदः पार्थविस्मयकृत्पार्थ प्रणवार्धप्रबोधनः कैलासयात्रा सुमुखो बदर्याश्रमभूषणः। घण्टाकर्णक्रियामौढ्यात् तोषितो भक्तवत्सलः। मुनिवृन्दादिभिर्ध्येयो घण्टाकर्णवरप्रदः। तपश्चर्यापरश्चीरवासाः पिङ्गजटाधरः। प्रत्यक्षीकृतभूतेशः शिवस्तोता शिवस्तुतः। कृष्णा स्वयंवरालोक कौतुकी सर्वसम्मतः। बलसंरम्भशमनो बलदर्शितपाण्डवः। यदि वेषार्जुनाभीष्टदायी सर्वात्मगोचरः। सुभद्रा फाल्गुनोद्वाहकर्ता प्रीणितफाल्गुनः। खाण्डवप्रीणितार्चिष्मान्मयदानवमोचनः। सुलभो राजसूयार्ह युधिष्ठिरनियोजकः। भीमार्दितजरासन्धो मागधात्मजराज्यदः। राजबन्धननिर्मोक्ता राजसूयाग्रपूजनः। चैद्याद्यसहनो भीष्मस्तुतः सात्वतपूर्वजः। सर्वात्मार्थसमाहर्ता मन्दराचलधारकः। यज्ञावतारः प्रह्लाद प्रतिज्ञा प्रतिपालकः। बलियज्ञसभाध्वंसी दृप्तक्षत्रकुलान्तकः। दशग्रीवान्तको जेता रेवती प्रेमवल्लभः। सर्वावताराधिष्ठाता वेदबाह्यविमोहनः। कलिदोषनिराकर्ता दशनामा दृढव्रतः। अमेयात्मा जगत्स्वामी वाग्मी चैद्यशिरोहरः। द्रौपदीरचितस्तोत्रः केशवः पुरुषोत्तमः। नारायणो मधुपतिः माधवो दोषवर्जितः। गोविन्दः पुण्डरीकाक्षो विष्णुश्च मधुसूदनः। त्रिविक्रमस्त्रिलोकेशो वामनः श्रीधरः पुमान्। ऋषिकेशो वासुदेवः पद्मनाभो महाह्रदः। दामोदरश्चतुर्व्यूहः पाञ्चालीमानरक्षणः। साल्वघ्नः समरश्लाघी दन्तवक्त्रनिबर्हणः। दामोदरप्रियसखा पृथुकास्वादनप्रियः। गृणी दामोदरश्रीदो गोपी पुनरवेक्षकः। गोपिका मुक्तिदो योगी दुर्वासस्तृप्तिकारकः। अविज्ञातव्रजाकीर्ण पाण्डवालोकनो जयी। पार्थसारथ्यनिरतः प्राज्ञः पाण्डवदूत्यकृत्। विदुरादित्य सन्तुष्टः कुन्ती सन्तोषदायकः। सुयोधन तिरस्कर्ता दुर्योधन विकारवित्। विदुराभिष्टुतो नित्यो वार्ष्णेयो मङ्गलात्मकः। पञ्चविंशतितत्त्वेशः चतुर्विंशतिदेहभाक्। सर्वानुग्राहकः सर्वदासार्ह सततार्चितः। अचिन्त्यो मधुरालापः साधुदर्शी दुरासदः। मनुष्यधर्मानुगतः कौरवेन्द्रक्षयेक्षिता। उपेन्द्रो दानवारातिः गुरुगीतो महाद्युतिः। ब्रह्मण्यदेव श्रुतिमान् गोब्राह्मणहिताशयः। वरशीलः शिवारम्भः सुविज्ञानविमूर्तिमान्। स्वभावशुद्धः सन्मित्रः सुशरण्यः सुलक्षणः। धृतराष्ट्रगतो दृष्टिप्रदः कर्णविभेदनः। प्रतोददृग्विश्वरूप विस्मारितधनञ्जयः। सामगानप्रियो धर्मधेनुर्वर्णोत्तमो व्ययः। चतुर्युगक्रियाकर्ता विश्वरूपप्रदर्शकः। ब्रह्मबोधपरित्रातपार्थो भीष्मार्धचक्रभृत्। अर्जुनायासविध्वंसी कालदंष्ट्राविभूषणः। सुजातानन्तमहिमा स्वप्नव्यापारितार्जुनः। अकालसन्ध्याघटनः चक्रान्तरितभास्करः। दुष्टप्रमदनः पार्थप्रतिज्ञापरिपालकः। सिन्धुराजशिरः पातस्थानभक्ता विवेकदृक्। सुभद्राशोकहरणो द्रोणोत्सेकादिविस्मितः। पार्थमन्युनिराकर्ता पाण्डवोत्सवदायकः। अङ्गुष्ठाक्रान्तकौन्तेय रथशक्तो हि शीर्षजित्। कालकोपप्रशमनो भीमसेन जयप्रदः। अश्वत्थामवधायास त्रातपाण्डुसुतः कृती। इशीकास्त्रप्रशमनो द्रौणिरक्षाविचक्षणः। पार्थापहारितद्रौणिचूडामणिरभङ्गुरः। धृतराष्ट्रपरामृष्ट भीमप्रतिकृतिस्मयः। भीष्मबुद्धिप्रदशान्त शरच्चन्द्रनिभाननः। गदाग्रजन्मा पाञ्चाली प्रतिज्ञा परिपालकः। गान्धारिकोपदृग्गुप्त धर्मसूनुरनामयः। प्रपन्नार्तिभयच्छेत्ता भीष्मशल्यव्यधापहः। शान्तशान्तनवोदीर्ण सर्वधर्मसमाहितः। स्मारित ब्रह्म विद्यार्थ प्रीतपार्थो महास्त्रवित्। प्रसाद परमोदारो गाङ्गेय सुगतिप्रदः। विपक्षपक्षक्षयकृत् परीक्षीत् प्राणरक्षणः। जगद्गुरुर्धर्मसूनोर्वाजिमेध प्रवर्तकः। विहितार्थाप्त सत्कारो मासकात् परिवर्तदः। उत्तङ्गहर्षदात्मीय दिव्यरूप प्रदर्शकः। जनकावगतस्वोक्त भारतः सर्वभावनः। असोढयादवोद्रेको विहिताप्तादिपूजनः। समुद्रस्थापिताश्चर्य मुसलो वृष्णिवाहकः। मुनिशापायुधः पद्मासनादित्रिदशार्धितः। वृष्णिप्रत्यवहारोत्कः स्वधामगमनोत्सुकः। प्रभासालोकनोद्युक्तो नानाविधनिमित्तकृत्। सर्वयादव संसेव्यः सर्वोत्कृष्टपरिच्छदः। वेलाकाननसञ्चारी वेलानिलहृतश्रमः। कालात्मा यादवोऽनन्त स्तुतिसन्तुष्टमानसः। द्विजालोकनसन्तुष्टः पुण्यतीर्थमहोत्सवः। सत्काराह्लादिताशेष भूसुरसुरवल्लभः। पुण्यतीर्थाप्लुतः पुण्यः पुण्यदस्तीर्थपावनः। विप्रसात्कृतगोकोटिशतकोटिसुवर्णदः। स्वमायामोहिताशेष वृष्णिवीरो विशेषजित्। जलजायुधनिर्देष्टा स्वात्मा वेशितयादवः। देवताभीष्टवरदः कृतकृत्यः प्रसन्नधीः। स्थिरशेषायुधबलः सहस्रफणिवीक्षणः। ब्रह्मवृक्षवरच्छायासीनः पद्मासनस्थितः। प्रत्यगात्मा स्वभावार्थः प्रणिधानपरायणः। व्याधेषु विद्धपूज्याङ्घ्रिः निषादभयमोचनः। पुलिन्दस्तुतिसन्तुष्टः पुलिन्दसुगतिप्रदः। दारुकार्पितपार्थादि करणीयोक्तिरीसिता। दिव्यदुन्दुभिसंयुक्तः पुष्पवृष्टिप्रपूजितः। पुराणः परमेशानः पूर्णभूमा परिष्टुतः। पतिराद्यः परं ब्रह्म परमात्मा परात्परः। पुराणः परमेशानः पूर्णभूमा परिष्टुतः। पतिराद्यः परं ब्रह्म परमात्मा परात्परः। श्री परमात्मा परात्पर ॐ नम इति। इदं सहस्रं कृष्णस्य नाम्नां सर्वार्थदायकम्। अनन्तरूपी भगवान् व्याख्यातादौ स्वयंभुवे। तेन प्रोक्तं वसिष्ठाय ततो लब्ध्वा पराशरः। व्यासाय तेन सम्प्रोक्तं सुको व्यासादवाप्तवान्। तच्छिष्टैर्बहुभिर्भूमौ ख्यापितं द्वापरे युगे। कृष्णाज्ञया हरिहरः कलौ प्रख्यापयद्विभुः। इदं पठति भक्त्या यः शृणोति च समाहितः। स्वसिद्ध्यै प्रार्थयन्त्येनं तीर्थक्षेत्रादिदेवताः। प्रायश्चित्तान्यशेषाणि नालं यानि व्यपोहितुम्। तानि पापानि नश्यन्ति सकृतस्य प्रशंसनात्। ऋणत्रयविमुक्तस्य श्रौतस्मार्तानुवर्तिनः। ऋषेस्त्रिमूर्तिरूपस्य फलं विन्देदिदं पठन्। इदन्नाम सहस्रं यः पठत्येतच्छृणोति च। शिवलिङ्गसहस्रस्य सप्रतिष्ठा फलं लभेत्। इदं किरीटी संजप्य जयी पाशुपदास्त्रभाक्। कृष्णस्य प्राणभूतः सन् कृष्णं सारथिमाप्नवान्। द्रौपद्या दमयन्त्या च सावित्र्या च सुशीलया। दुरितानि जितान्येतज्जपादाप्तं च वाञ्छितम्। किमिदं बहुना शंसन् मानवो मोदनिर्भरः। ब्रह्मानन्दमवाप्यान्ते कृष्णसायुज्यमाप्नुयात्। इति श्रीविष्णुधर्मोत्तरे श्रीकृष्णसहस्रनामस्तोत्रं सम्पूर्णम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि। पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। श्रीमात्रे।